ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। सक्ताः कर्मण्य विद्वांसो सक्ताः कर्मण्य विद्वांसो सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः कुर्याद् विद्वांस्तथा शक्तः कुर्याद् विद्वांस्तथा शक्तः चिकीर्षुर्लोकसंग्रहम् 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 न बुद्धिभेदं जनयेत् न बुद्धिभेदं जनयेत् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसंगिनाम् अज्ञानां कर्मसंगिनाम् अज्ञानां कर्मसंगिनाम् जोषयेत् सर्वकर्माणि जोषयेत् सर्वकर्माणि जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा अहंकार विमूढात्मा कर्ताहमिति मन्यते कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्या प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः
परधर्मो भयावहः। अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच अथ केन प्रयुक्तोऽयम् अथ केन प्रयुक्तोऽयम् अथ केन प्रयुक्तोऽयम् पापं चरति पूरुषः पापं चरति पूरुषः पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय अनिच्छन्नपि वार्ष्णेय अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः बलादिव नियोजितः बलादिव नियोजितः। श्रीभगवानुवाच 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 कामयेष क्रोधयेष कामयेष क्रोधयेष कामयेष क्रोधयेष रजोगुणसमुद्भवः रजोगुणसमुद्भवः रजोगुणसमुद्भवः। महाशनो महापाप्मा महाशनो महापाप्मा महाशनो महापाप्मा विद्येनमिह वैरिणम् विद्येनमिह वैरिणम् विद्येनमिह वैरिणम्। धूमेनाव्रियते वह्निर् धूमेनाव्रियते वह्निर् धूमेनाव्रियते वह्निर् यथादर्शो मलेन च यथादर्शो मलेन च यथादर्शो मलेन च यथोल्बेनावृतो गर्भस् यतोल्बेनावृतो गर्भस् यतोल्बेनावृतो गर्भस् तथा तेनेदमावृतम् तथा तेनेदमावृतम् तथा तेनेदमावृतम्। आवृतम् ज्ञानमेतेन आवृतम् ज्ञानमेतेन आवृतम् ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा ज्ञानिनो नित्यवैरिणा ज्ञानिनो नित्यवैरिणा। कामरूपेण कौन्तेय कामरूपेण कौन्तेय कामरूपेण कौन्तेय दुष्पूरेणानलेन च दुष्पूरेणानलेन च दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिर् इन्द्रियाणि मनोबुद्धिर् इन्द्रियाणि मनोबुद्धिर् अस्याधिष्ठानमुच्यते अस्याधिष्ठानमुच्यते अस्याधिष्ठानमुच्यते। एतैर्विमोहयत्येष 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 ज्ञानमावृत्य देहिनम् ज्ञानमावृत्य देहिनम् ज्ञानमावृत्य देहिनम्। तस्मात् त्वम् इन्द्रियाण्यादौ तस्मात् त्वम् इन्द्रियाण्यादौ तस्मात् त्वम् इन्द्रियाण्यादौ नियम्य भरतर्षभ नियम्य भरतर्षभ नियम्य भरतर्षभ। पाप्मानम् प्रजह्येनम् पाप्मानम् प्रजह्येनम् पाप्मानम् प्रजह्येनम् ज्ञानविज्ञाननाशनम् ज्ञानविज्ञाननाशनम् ज्ञानविज्ञाननाशनम्। इन्द्रियाणि पराण्याहुर् इन्द्रियाणि परानाहुर् इन्द्रियाणि परानाहुर् इन्द्रियेभ्यः परम् मनः इन्द्रियेभ्यः परम् मनः इन्द्रियेभ्यः परम् मनः। मनसस्तु परा बुद्धिर् मनसस्तु परा बुद्धिर् मनसस्तु परा बुद्धिर् यो बुद्धेः परतस्तु सः यो बुद्धेः परतस्तु सः यो बुद्धेः परतस्तु सः। एवम् बुद्धेः परम् बुद्ध्वा एवम् बुद्धेः परम् बुद्ध्वा एवम् बुद्धेः परम् बुद्ध्वा संस्तभ्यात्मानमात्मना संस्तभ्यात्मानमात्मना संस्तभ्यात्मानमात्मना। जहि शत्रुम् महाबाहो जहि शत्रुम् महाबाहो जहि शत्रुम् महाबाहो कामरूपम् दुरासदम् कामरूपम् दुरासदम् कामरूपम् दुरासदम्। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे।